ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ नमः तस्मै गणेशाय सर्वविघ्नविनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरेरपि सुमुखस्येकदन्तस्य कपिलो गजकर्णक लम्बोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुर्गणाध्यक्षो भालचन्द्रो गजाननम् द्वादशैतानि नामानि पठेत शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे सङ्कटे चैव विघ्नः तस्य न जायते। शुक्लाम्बरधरं देवं तदेव वर्णचतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नोपशान्तये। जपेत गणपतिस्तोत्रं षड्विमासे फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। ॐ ह्रीं क्लीं ह्रीं ज्ञानी नाम बीजेताधिदेवी भगवती शाबलादाघुष्यमोहाय महामाया प्रयच्छति। ॐ ह्रीं दुर्गे स्मृता हरति भीतिमशेषजन्तो स्वस्ते स्मृता मते मते स्वां ददाति दारिद्र्यदुःखव्यहारिणी कातुदन्या सर्वकारकरणाय सदा दयिता। ॐ ह्रीं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते। ॐ ह्रीं सर्वरूपे सर्वेशे सर्वशक्ति समन्विते भजेभ्यत्राहिनो देवी दुर्गे देवी नमोस्तुते। ॐ ह्रीं रोगान् शेषामहसि दुष्टारुष्टारुकामान् सकलान् भीष्टान् त्वामाश्रितानां नराणां त्वामाश्रिताया त्रेतां प्रयान्ति। ॐ ह्रीं शरणागतदीनार्धपरित्राणपरायणे सर्वस्यादि हरे देवी नारायणि नमोस्तुते। ह्रीं शर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी इमे त्वया कार्यमस्मद्वैरिविनाशनम्। ह्रीं जयन्ती मङ्गला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वदा नमोस्तुते। रुद्राय नमो नित्याय गौरी धात्रे नमो नमः। ज्योत्स्नाय ऐन्दुरूपिणे शुकाय शततम विदेहि देवी कल्याणं विदेहि परमां श्रियं यश देहि जय देहि यश दे दिशो जहि। ॐ औषधे चिन्तयेद विष्णुं भोजने च जनार्दनं शयने पद्मनाभं च विवाहे च प्रजापतिं युद्धे चक्रधरं देवं प्रवासे च त्रिविक्रमम् नारायणमतनुत्यागे श्रीधरं प्रियसङ्गमे दोस्वप्ने स्मर गोविन्द सङ्कटे मधुसूदनं कारणे नारसेह जपा विजलसायिनं जलमध्ये वराहं च पर्वते रघुनन्दनं गमने वामन च सर्वकार्येषु माधवम्। ॐ वासुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। मुखं करोति वाचालं पङ्गुं नन्दयते गिरिं यतकृपातमहं वन्दे परमानन्दमाधवम्। ॐ यस्य स्मरणमात्रेण जन्मसंसारबन्धनात् विमुच्यते नमः तस्मै विष्णवे प्रभविष्णवे।
मकर संक्रांति पर्व श्री पुरुषोत्तम योग श्री भगवान वाला ऊर्ध्वमूलमदः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यतं वेद स वेदवित् अधश्चोर्ध्वप्रसुता तस्य शाखा गुणप्रबुधा विषयप्रबलम् अधस्य मूलान्यनुसदतानि कर्मानुबन्धीनि मनुष्यलोके न रूपं चेदतोपलभ्यते नान्तो न चार्दिन च सम्प्रतिष्ठा अस्वस्थमेनं सुविरूढं मूलं शङ्खछत्रेन्द्रेण चिता ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः कृषिता पुराणी निर्माणमोहाजितसङ्गदोषाध्यात्मनिदेव अध्यात्मनित्या विनियुक्तकामा द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्ति मुदा पदं यं ततः न तदभासयते सूर्यो न शशाङ्कुरपावक यदगत्वा न निवर्तन्ते तद्धाम परमं मम ममेवासो जीवलोके जीवभूत सनातन मनसतानीन्द्रियाणि प्रभुस्थानि कर्षति शरीरं यदवाप्नोति यच्चाप्तग्रामदीश्वर गृहीत्विदानि संयाति वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामदं दिदं वापि भुजानं वा गुणामिदं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुष यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽव्यक्तात्मानो नैनं पश्यन्त चेतस यदादिजगतं तेजो जगद्भासयदखिलं यच्चन्द्रमसि यच्चाग्नो तत्तेजविधिमामकं गामाविषजभूतानि धारयाम्यमोजसा पुष्णामि चोषधि सर्वाः सोममुद्वारशात्मकम् अहं वैश्वानरो भूत्वा प्राणिनां देहमाधितः प्राणापानसमायुक्तपचामनिं चतुर्विधं सर्वशश्चाहं प्रतिसन्निहितोमत्तः स्मृतिज्ञानमोहन च वेदेश सर्वैरहमेव वेद्यो वेदान्तगुरुदेवविदेव चाहं द्वारिणो पुरुषो लोकेक्षरश्चाक्षरिव च क्षर सर्वाणि भूतानि कुतस्त्वक्षरोच्यते उत्तमः पुरुषोत्तन्यपरमात्मदुदायत यो लोकत्रयमाविश्य बिभर्त्य व्ययैश्वर यस्माक्षरमतीतोऽहमक्षरादविदोतमतोऽस्मि लोके वेदे च प्रथितपुरुषोत्तमम् यो मामेव शम्भुरो जानाति पुरुषोत्तमं स सर्वजपजति मां शरभावेन भारत इति गुह्यतमं शास्त्रमिदमुत्तमयानत एतद्बुधवा बुद्धिमान् स्यादकुतकोट्यश्च भारत ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनं उज्जयिन्यां महाकालमोकारमुनीश्वरं वरल्यां जनाथं जडाकिन्यां निविशङ्करं सेतुवन्देरुरामेशं नागेशं दारुकावने वाराणस्यातु विशेषं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं तु सुनेशं शिवालय एतानि ज्योतिर्लिङ्गानि प्रातःसायं पठेन रसतजन्मकृतं पापं स्मरणेन विनश्यति ॐ हरि ओं सहस्रशिरेखावुरुकः सहस्राक्षसहस्रपातं स भूमिगुं सर्वतः प्रीत्वा तिष्ठदशाङ्गुलं पुरुष एवेदगुं सर्वजदभूतं यजभाव्यं तोतामृतत्वशेषानुदन्नेनाधिरोहति एतावानस्य महिमादो यायाश्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादर्ध उदे दुर्गः पादोषेह भवत् पुनः ततो विभं जग्राम शासनानशने अपि ततो विराड जायत विराजो अधिपुरुगः तजातो अजरि सर्वस्यात् भूमिमथो पुरः
तस्माद्या सर्वभूतः संप्रेतं रेखदाजम् पशुता चक्रे वायव्यानारण्याग्राम्या च ये तस्माद्या सर्वभूतरेजः सामानि जगिरे छन्दागुंसि जगिरे तस्मादजुस्तस्माद्जायत तस्मात् सा जायन्त ये केचोभयादतः गावो जगिरे तस्मादस्माज्जाता जावयः तञ्जज्ञं बर्हिः प्रोक्षं पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या रेखय च ये जत्पुरुषं यदतुः कतिधा व्यकल्पयन् मोखं किं शासित किं बाहो किमूर्पादा उच्यते ब्राह्मणो शमुखमासितबाहुराजन्यक्रीतः औरोतादस्य च त्रेषावदभ्यां गुंसूत्रो जायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्रादवायश्च श्रोत्रादवायुष प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुंसिष्णोदौ समवर्तत पदभ्यां भूमिदिशः श्रोत्रा तथा लोकारकल्पयन् झट्पूर्वखेण हविखा देवा जज्ञमतन्वत वसन्तोऽस्यासिदाज्यं ग्रीक्मैद्मः शरद्दवेः सप्ताशासन्वरिधयत्रिः शतसमितः क्रीडाः देवाध्यगन्दनवान अवदध्नन् पुरुषं वसुं यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ श्रीशालिग्राम देवताभ्यो नमः श्रीकृष्णाभ्यां नमः नारायण वासुदेव परमात्मने नमोस्तुते।